सप्तमस्कन्धः अथ सप्तमोऽध्यायः 7th chapter। नारद उवाच एवं दैत्यसुतैः पृष्टः महाभागवतोऽसुरः उवाच स्मयमानस्तान् स्मरन्मदनुभाषितं। प्रह्लाद उवाच पितरिः प्रस्थितेऽस्माकं तपसे मन्दराचलं युद्धोद्यमं परं चक्रुः विबुधा दानवान् प्रति पिपीलिकैरहिरिव दिष्ट्या लोकोपतापनः पापेन पापो भक्षीति वादिनः वासवादयः तेषामतिबलोद्योगं निशम्यासुरयूथपाः वध्यमानासुरैर्भीता दुद्रुवः सर्वतो दिशं कलत्रपुत्रमित्राप्तान् गृहान् पशुपरिच्छदान् नावेक्षमाणास्त्वरिताः सर्वे प्राणपरीप्सवः व्यलुम्पन् राजशिबिरम् अमराजयकाङ्क्षिणः इन्द्रस्तु राजमहिषीं मातरं मम चाग्रहीत् नीयमाना भयोद्विग्नां रुदतीं कुररीमिव यदृच्छया गतस्तत्र देवर्षिः ददृशे पथि प्राहमैनां सुरपते नेतुमर्हस्य नागसं मुञ्च मुञ्च महाभाग सतीं परपरिग्रहम् इन्द्र उवाच आस्ते स्याचटरे वीर्यम् अविषह्यं सुरद्विषः आस्यतां यावत् प्रसवं मोक्ष्येऽर्थपदवीं गतः। नारद उवाच अयं निष्किल्बिषः साक्षात् महाभागवतो महान् त्वया न प्राप्स्यते संस्थाम् अनन्तानुचरो बली इत्युक्तस्तां विहायेन्द्रः देवर्षेर्मानयन् वचः अनन्तप्रियभक्त्यैनां परिक्रम्य दिवं ययौ ततो नो मातरं ऋषिः समानीय निजाश्रमम् आश्वास्ये होष्यतां वत्से यावत्ते भर्तुरागमः ततेत्यवात्सी देवर्षेः अन्तिसाप्य कुतो भयाम् यावद्दैत्यपतिर्घोरात् तपसो न न्यवर्तत ऋषिं पर्यचरत्तत्र भक्त्या परमया सती अन्तर्वत्नी स्वगर्भस्य क्षेमायेच्छाः प्रसूतये ऋषिकारुणिकस्तस्याः प्रादादुभयमीश्वरः धर्मस्य तत्त्वं ज्ञानं च मामपि उद्दिश्य निर्मलं तत्तु कालस्य दीर्घत्वात् स्त्रीत्वात् मातु स्थिरो दधे ऋषिणानुगृहीतं मां नाधुनाप्यजहात् स्मृतिः भवताम् अपि भूयान्मे यदि श्रद्धदते वचः वैशारदी धीश्रद्धातः स्त्रीबालानां च मे यथा जन्माद्या षडिमे भावा दृष्टा देहस्य न आत्मनः फलानामिव वृक्षस्य कालेन ईश्वरमूर्तिना आत्मा नित्यो व्ययशुद्ध एकक्षेत्रज्ञ आश्रयः अविक्रियस्वदृग् हेतुः व्यापको संज्ञनावृतः एतैद्वादशभिर्विद्वान् आत्मनः लक्षणैः परैः अहं ममेति असद्भावं देहादौ मोहजं त्यजेत् स्वर्णं यथाग्रावसु हेमकारः क्षेत्रेषु योगैः सदभिज्ञ आप्नुयात् क्षेत्रेषु देहेषु तथात्मयोगैः अध्यात्मविद्ब्रह्मगतिं लभेत अष्टो प्रकृतयः प्रोक्ताः त्रय एव हि तद्गुणाः विकारा षोडशाचार्यैः पुमानेकः समन्वयात् देहस्तु सर्वसङ्घातः जगत्तस्तुरिति द्विधा अत्रैव मृग्यपुरुषः नेति नेतीत्यतत्यजन् अन्वयव्यतिरेकेण विवेकेनोषतात्मना सर्गस्थानसमाम्नायैः विमृशद्भिरसत्वरैः बुद्धिर्जागरणं स्वप्नः सुषुप्तिरिति वृत्तयः तायेनैवानुभूयन्ते सोऽध्यक्षः पुरुषः परः एभिस्त्रिवर्णैः पर्यस्तैः बुद्धिभेदैः क्रियोद्भवैः स्वरूपमात्मनो बुध्येत् गन्धैर्वायुमिवान्वयात्
एतद्वारो हि संसारः गुणकर्मनिबन्धनः अज्ञानमूलोपार्थोऽपि पुंसस्वप्नैवेश्यते तस्माद् भवद्भिः कर्तव्यं कर्मणां त्रिगुणात्मना बीजनिर्हरणं योगः प्रवाहो परमोदियः तत्रोपायसहस्राणाम् अयं भगवतोदितः यदीश्वरे भगवति यथायैरञ्जसारथिः गुरुशुश्रूषया भक्त्या सर्वलब्धार्पणेन च सङ्गेन साधुभक्तानाम् ईश्वराराधनेन च श्रद्धया तत्कथायां च कीर्तनैर्गुणकर्मणां तत्पादाम्बुरुहध्यानात् तल्लिङ्गेक्षार्हणादिभिः हरिः सर्वेषु भूतेषु भगवानास्त ईश्वरः इति भूतानि मनसा कामैस्तैः साधु मानयेत् एवं निर्जितषड्वर्गैः क्रियते भक्तिरीश्वरे वासुदेवे भगवति यया संलभते रतिं निशम्य कर्माणि गुणानतुल्यान् वीर्याणि लीलातनुभिकृतानि यदाति हर्षोत्पुलकाश्रुगद्गदं प्रोत्कण्ठ उद्गायति रौतिनृत्यति यदा ग्रहग्रस्त इव क्वचिद् हसति आक्रन्दते ध्यायति वन्दते जनं मुहुष्वसन् भक्तिहरे जगत्पते नारायणेत्यात्ममतिर्गतत्रपः तदा पुमान् मुक्तसमस्तबन्धनः तद्भावभावानुकृशाशया कृतिः निर्दग्धबीजानुशयो महीयसा भक्तिः प्रयोगेन समेत्यधोक्षजम् अधोक्षजालम्बमिहाशुभात्मनः शरीरिणः संसृतिचक्रशातनं तद्ब्रह्मनिर्वाणसुखं विदुर्बुधाः ततो भजध्वं हृदये हृदीश्वरं कोटिः प्रयासोऽसुरबालका हरेः उपासने स्वे हृदि छिद्रवत्सतः स्वस्यात्मनस्य क्युरशेषदेहिनां सामान्यतः किं विषयोपपादनैः रायकलत्रं पशवः सुतादयो गृहामये कुञ्जरकोशभूतयः सर्वेऽर्थकामाक्षणभङ्गुरायुषः कुर्वन्ति मर्त्यस्य कियत्प्रियञ्चलाः एवं हि लोकाकृतुभिकृता अमे क्षयिष्टवः सातिशयाननिर्मलाः तस्मात् अदृष्टश्रुतदूषणं परं भक्त्यैकयेशं भजतात्मलब्धये यद्येत्यतर्क्येह कर्माणि विद्वन्मान्यसकृन्नरः करोत्यतो विपर्यासम् अमोघं विन्दते फलं सुखाय दुःखमोक्षाय संकल्प इह कर्मिणः सदाप्नोति हया दुःखम् अनीहाया सुखावृतः कामान् कामयते काम्यैः यदर्थमिह पूरुषः स वै देहस्तु पारक्यो भङ्गुरो यात्युपैति च किमुव्यवहितापत्यदारागारधनादयः राज्यं कोशगजामात्यवृत्याप्ता ममतास्पदाः किमेतैरात्मनस्तुच्छैः सह देहेन नश्वरैः अनर्थैः अर्थसङ्काशैः नित्यानन्दमहोदधेः निरूप्यतामिह स्वार्थः कियान् देहभृतोऽसुराः निषेकादिष्पवस्थासु क्लिश्यमानस्य कर्मभिः कर्माण्यारभते देही देहेनात्मानुवर्तिना कर्मभिः तनुते देहम् उभयं तु अविवेकतः तस्मादर्थाश्च कामाश्च धर्माश्च यदपाश्रयाः भजतानीहयात्मानम् अनीहं हरिमीश्वरं सर्वेषामपि भूतानां हरिः आत्मेश्वरः प्रियः भूतैर्महद्भिस्वकृतैः कृतानां जीवसंकितः देवोऽसुरो मनुष्यो वा यक्षो गन्धर्व एव च भजन्मुकुन्दचरणं स्वस्तिमान् स्याद्यथा वयं नालं द्विजत्वं देवत्वं ऋषित्वं वासुरात्मजाः प्रीणनाय मुकुन्दस्य न वृत्तं न बहुज्ञता न दानं न तपो निज्या न शौचं न व्रतानि च प्रीयते मलया भक्त्या
हरिहि अन्यत् विडम्बनं ततो हरो भगवती भक्तिं कुरुत दानवाः आत्मौपम्येन सर्वत्र सर्वभूत्वात्मनीश्वरे दैत्येया यक्षरक्षांसि स्त्रियः शूद्रा व्रजौकसः खगा मृगाः पापजीवाः सन्ति हि यच्युततां गताः एतावानेव लोकेऽस्मिन् पुंसः स्वार्थः परस्पृतः एकान्तभक्तिर्गोविन्दे यत्सर्वत्र तदीक्षणम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादानुचरिते दैत्यपुत्रानुशासनं नाम सप्तमोऽध्यायः। श्री अरगे नमः, श्री अरगे नमः, श्री अरगे नमः।